नमो नमः। मम नाम सम्यक् जैनः। अहम् इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयेन सञ्चालितः श्रीराजीवगान्धीपरिसरे अहं पठन् अस्मि। तत्र अहं शिक्षाशास्त्रीविद्याशाखायाः छात्रः अस्मि। तस्मिन् विभागे पर्यावरणशिक्षा एकं पत्रम् अस्ति। तत्र लर्निङ्ग् बै डूयिङ्ग् मेथड् माध्यमेन अस्माकं कृते एकः कार्यं दत्तमासीत्। तत्र किम् अस्ति ज्ञास्यामः। अस्मत् श्रीराजीवगान्धीपरिसरस्य शिक्षाशास्त्रविद्याशाखापक्षतः गते फरवरी मासस्य 25 तमे दिनाङ्के पर्यावरणशिक्षा इति पत्रस्य अङ्गत्वेन कक्षाप्रकोष्ठात् बहिः अनुभवात्मकं शिक्षणं दत्तम् आसीत्। तत्र समीपी शिक्षाशास्त्री द्वितीयवर्षीयपरिसरस्य बालकाच्छात्रावासस्य पुरतः विद्यमानस्य आम्रवाटिकां गत्वा आम्रवृक्षैः सह तथा इतरवृक्षैः सह तादात्म्यसम्बन्धम् अवाप्य विशिष्ट अनुभवं प्राप्तवन्तः। अहं तद्दिने परिसरे नासम्। अतः तदनन्तरदिवसे अहं परिसरम् आगत्य छात्राणां पक्षतः परियोजनायाः इतिवृत्तं ज्ञात्वा विभागप्राध्यापकान् च पृष्ट्वा एकाकी एव तत्र गत्वा अनुभवं प्राप्तवान्। तत्र उषित्वा मम मनसि अनेकाः विचाराः आगताः। तत्र अहम् अनुभूतं किम् अहं तत्र गत्वा एकस्य आम्रवृक्षस्य अधोभागे शान्तचित्ते एकाग्रभूत्वा उपविष्टवान्। तदानीं समयः 10 ततः खगाः तादृशाः नासन् यथा प्रातःकाले भवन्ति। तथापि अहं वृक्षस्योपरि एकं विहङ्गं दृष्टवान्। सः महता आनन्देन वृक्षस्य फलं तत्रैव उपविश्य खादन् आसीत्। तत्र मध्ये मध्ये मन्दं मन्दं पवनं वाति। अहं चिन्तितवान् यत् वृक्षः आनन्दे अस्ति। तत्र अहम् उपविश्य तेन वृक्षेण सह किञ्चित् सम्भाषणं कृतवान्। सम्भाषणवेलायां वृक्षस्य कृते आनन्दस्य कारणं पृष्टवान्। ततः सः अवदत्, परह्यः भवतः कक्षायां छात्राः आगत्य 1 घण्टामात्रैव यापितवन्तः। तत्र एकः मम कष्टस्य कारणं पृष्ट्वा गतवान् आसीत्। तदनु अपराह्ने सः मम कष्टस्य कारणरूपी शिलाखण्डानि पुनश्च प्लास्टिक् इत्यादीनि मम अधोभागात् आगत्य छात्राः अपसारितवन्तः। ततः भवान् अपि समवस्त्रं धृत्वा आगतवान् इति दृष्ट्वा चिन्तितवान् यत् भवान् अपि शिक्षाशास्त्रीछात्राः। शिक्षाशास्त्रीछात्राणां कार्यं दृष्ट्वा मम बहु आनन्दं भवति। एते छात्राः एव सर्वदा परिसरस्य स्वच्छताकार्यं साधयन्ति। एतेन सम्भाषणेन मम कक्षायाः छात्राणां गुणकीर्तनं श्रुत्वा अहम् आनन्दितः अभवम्। इतोपि मम अनुभूतं मानवः सर्वदा स्वीयकार्येषु निमग्नः भवति, किन्तु सर्वदा सुखी एव भवति इति वक्तुं तु न शक्नुमः। यदा कदापि दुःखमपि भवति तन्निवारणाय प्रकृतिः प्रति गत्वा दुःखस्य निवारणोपायान् चिन्तयेत्। तया नाम प्रकृत्या समीचीनम् उत्तरं प्राप्य सुदृढमनश्शक्त्या कार्यं कुर्यात्। अत्र छात्राः किं कुर्वन्तः सन्ति? अत्र छात्राः मिलित्वा तत्र स्वच्छताकार्यं कुर्वन्तः सन्ति। ईदृशी विचारधाराम् उदरीकृत्य अस्माकं परिसरे प्रायोगिकशिक्षणसन्दर्भे एक्स्पेरिमेण्टल् एजुकेशन् अस्मभ्यम् अभ्यासः अकार्षीत्। तत्र अस्माकं 15 निमेषान् यावत् प्रकृत्या सह चिन्तनम् अभवत्। तत्र मया प्राप्तम् अनुभवः कः जिज्ञासाम् उच्यते जागतिक उष्णता ग्लोबल वार्मिंग।
एतादृशम् अनेकाः विषयाः मम मनसि आगतवान्। इतोपि मम मनसि विचारः आगतः। तत्र अर्धघण्टां यापयित्वा वृक्षेण सह सम्भाषणं च कृत्वा अहं ज्ञातवान् यत् वृक्षः अस्मान् यथा उपकरोति तथा अस्माभिरपि उपकारः कर्तव्यः। वयं न कुर्मश्चेत् ते वृक्षाः दुःखी भूत्वा म्रियन्ते। अतः एवं वक्तुं शक्नुमः, अहो येषां वरं जन्म सर्वप्राण्युपजीवनं धन्यमहिरुहायेभ्यो निरासां यान्ति नार्थिनः। प्रकृते यत् सौन्दर्यं वर्तते तस्य हान्युत्पादकेषु महत् किम् इत्युक्ते तत् प्लास्टिक् एव इति सर्वेपि जानन्ति एव। किन्तु तेन विना जीवनं दुष्करम् इति स्थितिः मानवेषु दृश्यते। प्रकृतौ सर्वत्र प्लास्टिक् एव राजते इत्यतः अस्माभिः सर्वैरपि एतस्य उपयोगः न्यूनीकर्तव्यः। तथैव उपयुक्तम् अपि 3R इति सूत्रमाध्यमेन रिड्यूस्, रिसैकल्, रीयूज् कृत्वा प्रकृतेः संरक्षणम् अवश्यं कर्तव्यम्। अहं तद्दिने तत्र एकः सङ्कल्पः कृतवान्। वृक्षेण या समस्या उक्ता ता सम्यग् रूपेण निवारयामः। सर्वदा मनसः शान्त्यर्थं बहिः गन्तव्यम् इत्यपेक्षया कक्षायाम् अपि किञ्चित् तूष्णीम् उपविशामः चेत् सम्यक् भवति। वृक्षाः यथा फलपुष्पं पत्रकाष्ठमाध्यमेन सर्वां तोषयति, परोपकारान् च करोति, तथा वयमपि परोपकारविषये अवश्यं चिन्तयामः, किन्तु तद् आदौ वृक्षस्य हानिं न जनयामः। पश्यतु अत्र किमस्ति। अत्र एकः जनः वृक्षस्य कर्तनं कुर्वन् अस्ति, परन्तु एका महिला गत्वा तत्र जनः कृते वदति, एवं मा करोतु, यदि कर्तनं कर्तुम् इच्छति चेत् मह्यं प्रथमं कर्तयतु, अनन्तरं वृक्षस्य कर्तयतु। एतादृशं वयमपि कर्तुं शक्नुमः। एते जनाः किं कुर्वन्तः सन्ति? एते जनाः स्वच्छताकार्यं कुर्वन्तः सन्ति। अस्तु, इतोपि अहं चिन्तितवान् वृक्षारोपणम् अति आवश्यकं। वृक्षारोपणं कर्तव्यं। जन्मदिन वयं किं कुर्मः? जन्मदिनम् आगच्छति चेत् वयं सर्वे गत्वा पार्टी इत्यादि कुर्वन्ति, परन्तु वयं सर्वे मिलित्वा जन्मदिवसे वृक्षारोपणं कर्तुं शक्नुमः। प्रायः अस्मिन् काले सर्वेभ्यः जन्मदिने वृक्षारोपणं कुर्वन्ति। तेन परिसरस्य वृद्धिः भवति, उत्तमवायुसञ्चारः अस्माकं परितः भवति, तेन आरोग्यसमस्याः नश्यन्ति, तथा उत्तममानसिकस्थितिः अस्माकं भवति। परिवेशस्वच्छता। अनन्तरं प्लास्टिक् इत्यस्य न्यूनः उपयोगे सति अपि तस्य सम्यक् स्थापनं, पुनर्नवीकरणार्थं प्रेषणम्। यदि प्लास्टिक् इत्यादि उपयोगः कर्तव्यः चेत् वयं RRRR इत्युक्ते नाम रीयूज्, रिसैकल्, रिपेयर्, रिड्यूस् नाम यत् अपि वस्तुं वयं स्वीकुर्मः तस्य पुनः उपयोगः कर्तव्यः, नाम तस्य पुनर्निर्माणार्थम् उपयोगाय भवेत्। यत् इलेक्ट्रानिक् वस्तु भवति तस्य उपयोगः न्यूनीकर्तव्यः, नाम अस्य सूत्रस्य अनुसरणं कर्तव्यम् इति। एतदर्थम् एवं सर्वे चिन्तनं कृत्वा अहं सङ्कल्पः कृतवान्, भवन्तः सर्वे अपि एकं कार्यं कुर्वन्तु, पर्यावरणस्य संरक्षणं कुर्वन्तु इति। धन्यवादः।